नमो नमः महोदयः। आचार्य सर्वेभ्यः प्रणामः। नमो नमः महोदय। भवतु आरम्भः भवेत्। आं महोदय, निवेदयामि इदानीं। सर्वेभ्यः नमः। अस्याः 10-रूप्यकक्षायाः प्रारम्भे मङ्गलाचरणार्थम् अहम् अद्य श्रीमतः सुबोधकुमार साहू महोदयान् सादरं निवेदयामि। एते महोदयाः सन्ति कोलम्बा महाविद्यालये संविदा सहायक प्राध्यापकरूपेण कार्यं कुर्वन्तः सन्ति। पुनः संस्कृतभारती दृष्ट्या हजारीबाग जनपदस्य शिक्षणप्रमुखाः अपि एते महोदयाः सन्ति। इदानीम् अहं मङ्गलाचरणार्थं महोदयान् निवेदयामि। नमो नमः महोदय। या सृष्टिः स्रष्टुराद्या वहति विधिहुतं याः वीर्याच्च होत्री ये द्वे काले विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वम् या माहु सर्वबीज प्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु वस्तभिराष्टाभिरीशः। नमो नमः महोदय। आम्, धन्यवादाः महोदयाः। इदानीं अद्यतन 10-रूप्यकक्षायाः अद्यतन कक्षायाम् अद्यतन व्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः अस्तु। सुबोध साहू महोदयेन मङ्गलाचरणं तु कृतं, परन्तु वस्तुतः छन्दसः अनुरोधेनैव उच्चारणं भवेत्। श्लोकेषु यद्यपि गणरूपे गणानां निर्देशपूर्वकं छन्दोमयता भवति इति निर्दिष्टमस्ति, परन्तु मध्ये मध्ये एकम् अपरमपि वस्तु आगच्छति, यद् वस्तु यतिः इति कथ्यते। अर्थात् कुत्र कुत्र विराम रूपेण भवेत् इति। अतएव परन्तु तस्य आवश्यकता न भवति। यदि वयं सम्यक् रूपेण छन्ददृष्ट्या उच्चारणं कुर्मः तदा स्वयमेव यतिः आगच्छति, तस्य आवश्यकता न भवति। अतएव तद्दृष्ट्या उच्चारणं सम्यक् आसीत् इति नाहं कथयिष्यामि। पुनश्च ये द्वे काले विधत्तः न ये द्वे कालं विधत्तः इत्यस्ति। अस्तु, तथापि शोभनं, सम्यक् रूपेण स्मरणम् आसीत्। अधुना विषयस्य स्थापनं। मधुलिका जी आगता अस्ति? आगता अस्ति। एषा पुनः यः पूर्वरङ्गविषये उक्तवती, अतएव अद्य अहं भरतमुनेः नाट्यशास्त्रं स्वीकृत्य आगतोऽस्मि। नाट्य यद्यपि मया राजवंश सहाय हीरा इत्यस्य भारतीय साहित्यशास्त्र कोश इति अस्ति, तं प्रदर्शितवान् आसम्। तत्र यत् विवेचनम् आसीत् तत् मया श्रावितम् आसीत्, परन्तु अद्य तस्य किञ्चित् विस्तरेण विवेचनं भवेत्। एतदर्थं मया नाट्यशास्त्रम् एव साक्षात् स्वीकृतम् अस्ति। नाट्यशास्त्रस्य यथा वयं जानीमः 37 अथवा 37 अध्यायाः तत्र सन्ति, परन्तु
पंचमे अध्याये आचार्येण भरतेन अथवा भरतमुनिना पूर्वरङ्गस्य विवेचनं कृतमस्ति। तत्र आरम्भतः एव पूर्वरङ्गविषये अस्ति, परन्तु सप्तमश्लोकतः तस्य लक्षणं दत्तमस्ति। यस्माद् रङ्गे प्रयोगोऽयं पूर्वमेव प्रयुज्यते तस्मादयं पूर्वरङ्गो विज्ञेयो द्विजसप्तमः। यस्मात् रङ्गे प्रयोगोऽयं पूर्वमेव प्रयुज्यते, अर्थात रङ्गतः पूर्वं यत् प्रयुज्यते तत् पूर्वरङ्गमिति। तस्मादयं पूर्वरङ्गः, अतएव अस्य नाम पूर्वरङ्गः इति विज्ञेयः द्विजसप्तमः। इत्थं पूर्वरङ्गः कः इति साहित्यदर्पणे अपि उक्तमासीत्। यस्माद् रङ्गे प्रयोगोऽयं पूर्वमेव प्रयुज्यते तस्मादयं पूर्वरङ्गः इति साहित्यदर्पणे अपि अस्ति। अस्तु, तर्हि पूर्वरङ्गस्य अनेके विभागाः कृताः सन्ति। तत्र पूर्वमुक्तमस्ति यत् अस्यांगानि तु कार्याणि यथावद् अनुपूर्वशः तन्त्री भाण्ड समायोगे पाठ्ययोगकृतैस्तथा। अत्र तु स्पष्टता अस्ति यत् नाटकात् पूर्वं पूर्वरङ्गः भवेत्। तस्मिन् पूर्वरङ्गे किं भवति तर्हि अस्यांगानि तु कार्याणि यथावत् अनुपूर्वशः, यथाक्रमम् एते विषयाः स्थापनीयाः भवन्ति। तेषां विवेचनम् अग्रे अस्ति। तत्र अस्ति तन्त्री भाण्ड समायोगे पाठ्ययोगकृतैस्तथा। तन्त्रीवाद्यम् अर्थात वीणादयः तन्त्रीवाद्यरूपेण सन्ति। भाण्डादयः मृदङ्गादयः सन्ति। ये भाण्डाः सन्ति तर्हि तन्त्रीवाद्यं भवेत्, मृदङ्गादयः स्युः। पुनश्च पाठ्यमपि किञ्चित् पाठ्यम् अपि किञ्चित् भवेत्। इत्थं पूर्वरङ्गे एते विषयाः भवेत्। तदनन्तरं यथा तस्मिन् दिवसे अपि मया उक्तमासीत् यत् 9 अङ्गानि तस्य भवन्ति। तेषां 9 अङ्गानां विवेचनं वस्तुतः भरतमुनेः नाट्यशास्त्रे एव अस्ति। अत्र तानि पूर्वरङ्गस्य अङ्गानि सन्ति, 9 सन्ति, यानि नेपथ्ये अन्तः भागे भवन्ति, 10 भवन्ति ये नेपथ्यतः बहिः भवन्ति। अर्थात् येषां प्रदर्शनस्य आवश्यकता नास्ति तानि अन्तः भवन्ति। येषां प्रदर्शनमपि सामाजिकैः भवेत् तानि अङ्गानि बहिः स्थाप्यन्ते, अर्थात् रङ्गमञ्चोपरि स्थाप्यन्ते। एतानि 10 भवन्ति। तर्हि अत्र कानि कानि सन्ति तत्र श्लोकबद्धरूपेण उल्लिखितमस्ति। पुनश्च सर्वेषामपि एकैकशः लक्षणं दत्तमस्ति। यथा सर्वप्रथममस्ति प्रत्याहार। अस्य विवेचनमस्ति कुतपस्य च विन्यासः प्रत्याहार इति स्मृतः। अत्र हिन्द्यां यत् अस्ति तत् श्रावयामि, शीघ्रता भविष्यति। प्रत्याहार वाद्य यंत्रों का उचित या निर्धारित स्थान पर व्यवस्थित स्थापन प्रत्याहार कहलाता है। वाद्य यंत्राणि कुत्र कुत्र स्थापनीयानि इति अस्य विवेचनम् अभिनवगुप्ते विस्तरेण अस्ति। तद्विषये अत्र उल्लिखितमस्ति। अभिनवगुप्त पादाचार्य के अनुसार गायक वादकों को अपने वाद्यों के साथ बिठाने की व्यवस्था करवाना, उनको उचित या निर्धारित स्थान पर आसीन करवाना। इसका क्रम यह है कि नेपथ्य गृह के द्वार पर पूर्व की ओर मुंह करके मृदंग वादक मार्दंगिक
उसकी बाईं ओर दो पड़व ढोल जैसे वाद्य के वादक, रंगपीठ के दाहिनी ओर उत्तर की ओर मुख किए हुए गायक तथा इसी के आगे दक्षिण की ओर मुख किए हुए गायिकाएं बैठती हैं। बहु विस्तरेण विवेचनम तत्र प्राप्यते। गायकों के बाईं ओर बांसुरी वादक वैणिका। इस प्रकार वाद्य वादकों का निर्धारित स्थान ग्रहण करना ही प्रत्याहार है। कुत्र कुत्र वाद्य यंत्र वादका भविष्यन्ति तस्य निर्धारणम एव प्रत्याहार। अर्थात नवदश अंगेषु प्रथमम अंगमस्ति प्रत्याहार। तत्र किमस्ति यत् के वादकाः कुत्र कुत्र उपवेशनं कुर्युः इति अस्य निर्धारणं यत्र भवति तत् अंगम प्रत्याहारः इति। तदनन्तरं यथावतरणं प्रोक्तं गायकानां निवेशनम्। अग्रे अस्ति अवतरणम्। गायक तथा गायिकाओं को अपने अपने निर्धारित स्थान पर बैठाना अवतरण कहलाता है। व्यवस्था प्रत्याहार। अब पुनः तेषां तत्र तत्र व्यवस्थित रूपेण स्थापनम् अवतरणम्। तदनन्तरम् आरम्भ। परिगीत क्रियारंभ आरंभ इति कीर्तितः। गान क्रिया के हेतु कंठ द्वारा आलाप आदि का आरंभ करना आरंभ कहलाता है। वस्तुतः किं भवति? भवती मधुलिका वर्मा सम्यक् रूपेण जानाति, यतोहि भवती गायनं करोति। गायनात् पूर्वम् आलापादिकं भवति। तर्हि आलापादिकं यद् भवति तत् अपि अंगमस्ति पूर्वरंगस्य। तत् अंगम आरंभ इति कथ्यते। चतुर्थम अंगमस्ति आश्रावण। आतोद्य रंजनार्थस्तु भवेत् आश्रावणा विधिः। आतोद्य वादनम इत्थम यदा भवति ते वाद्ययंत्रा आतोद्यः उच्यन्ते। तर्हि वादन के पूर्व वाद्यों की वादन हेतु उचित व्यवस्था पूर्वक स्थिति के अनुसार एक रूपता लाना आश्रावणा कहलाता है। इत्थं प्रतीयते यत् सर्वे ये वादकाः भवन्ति ते परस्परं योजयन्ति यत् भवतः सम्यक् अस्ति न वा। कस्यापि उग्र रूपेण भवेत्, कस्यापि निम्न रूपेण भवेत्, कस्यापि मध्यम रूपेण भवेत्। इत्थं न, सर्वेषां ताललयात्मकता सम्यक् भवेत् इति आश्रमणा प्रतीयते। तदनन्तरं वक्त्रपाणि। वाद्य वृत्ति विभागार्थम वक्त्रपाणि विधीयते। वाद्यों का विभिन्न वृत्तियों या स्थितियों का वादन की दशा में ध्यान से पुनः विभाग ज्ञान हेतु सुनना वक्त्रपाणि इति कथ्यते। यदा आश्रामण अभवत् तदनन्तरम् एकः सम्यक् रूपेण वाद्ययन्त्राणां स्थितिं सम्यक् कृतवान् न वा इत्यस्य श्रवणं यद् भविष्यति, यत् भवतः सम्यक् अस्ति, भवतः सम्यक् अस्ति, भवतः सम्यक् न प्रतीयते, इत्थं यदा क्रियते तत् वक्त्रपाणिः इति। चिन्तयतु केन प्रकारेण अति सूक्ष्मतायां सर्वे विषयाः विवेचिताः सन्ति। तदनन्तरं परिघट्टना। तंत्रोजः करणार्थं तु भवेच्च परिघट्टना। वीणा आदि तंतु वाद्यों का वादन हेतु आस्फालन या सारणा। किं भवति आस्फालन सारणा? सा परिघट्टना इति कथ्यते। अर्थात् तेषां सम्यक् रूपेण सन्धारणं भवेत् इति। नाहं तत्र वाद्ययन्त्राणां विषये किञ्चित् जानामि, गीतादि विषये अपि न जानामि। अस्तु, तदनन्तरम् अस्ति संघोटना।
संघोटना यथा पाणि विभागार्थम भवेत संघोटना विधि। हाथों से वाद्यों यानी ताल वाद्यों और अनुबद्ध वाद्यों पीट कर जो होता है मृदंग, ढोलक, मृदंग आदि, तरी ताल वाद्यों, अनुबद्ध वाद्यों का या भांडादि पर प्रहार कर फिर उन्हें फिर से ठीक करने पर सुनना संघोटना है। ते किम कुर्वन्ति संप्रति तबला भवति तर्हि तबलायां यत् गुलिकाः भवन्ति तान् गुलिकान् सम्यक् रूपेण कृत्वा हथौड़ी यद् भवति तेन सम्यक् ते वादयन्ति कुर्वन्ति इत्थं यत् भविष्यति तत् भवति संघोटना इति। अग्रे अस्ति मार्गासारित तंत्री भाण्ड समायोगान् मार्गासारितम् इष्यते। मार्गासारितम् किं भवति? वीणा तथा भाण्ड अनुबद्ध वाद्यों की समवेत मिश्रित ध्वनि का प्रयोग मार्गासारित कहलाता है। अधुना द्वयोः संगति संजाता तर्हि द्वयोः संगति सम्यक् रूपेण अस्ति न वा इत्यस्य यदा परिज्ञानं भवति तत् अंगम भवति मार्गासारितम्। तदनन्तरम् आसारितम्। आसारिते किं भवति? कलापात विभागार्थम भवेत आसारित क्रिया। कला या मात्रा के जिसका ताल में प्रमुख उपयोग रहता है विभाग हेतु होने वाली वाद्य वादन क्रिया आसारित कहलाती है। आसारित इत्यत्र अत्र दत्तमस्ति श्रम्या आदि क्रियाओं के द्वारा कलाओं के पात या पतन काल की गिनती करना जिससे विभाग स्पष्ट हो जाए आसारित कहलाता है। प्रत्याहार से लेकर आसारित पर्यंत अंगों की योजना यवनिका के अंदर संपन्न की जाती है। इन प्रयोगों के संपन्न करने के पास बहिर्गीत के अंतर्गत बाहर की ओर गीत विधि आदि की योजना की जाती है। अर्थात यवनिकातः बहि ये भविष्यन्ति ते दश सन्ति तर्हि दश अंगानि बहि भवन्ति। तानि कानि कानि सन्ति? तत्र प्रथमम् अस्ति गीत विधि। कीर्तनात् देवतानां च गेयो गीत विधिस्तथा। देवताओं के कीर्ति विस्तार या प्रशंसा में प्रस्तुत किए गए गान गीत विधि कहलाते हैं। प्रतीयते यत् नांदी अत्र अस्ति। नांदी तो भवत्येव। गुरुरंगे नांदी सर्व प्रमुखा भवति। अस्य उल्लेखः शास्त्रेषु अस्ति। तर्हि गीत विधि। पुनः अग्रे अस्ति उत्थापना। ततः परम प्रवक्ष्यामि उत्थापन विधि क्रियां यस्माद् उत्थापयन्त्यत्र प्रयोगं नांदी पाठका। तत्र नांदी पाठका पूर्वमेव तुरंगेस्मिन् तस्माद् उत्थापनं स्मृतम्। अब मैं उत्थापन विधि का कार्य बतलाता हूँ। भरता कथयति क्योंकि यह विधि नांदी पाठकों के द्वारा सर्वप्रथम रंगमंच पर कार्य प्रारंभ करवाती है, इसलिए इसे उत्थापना कहते हैं। उत्थापना सर्वप्रथम मंच पर किया जाना वाला प्रयोग है। प्रथम प्रयोग अस्ति रंगमंचोपरि यह सर्वप्रथमं प्रयोगः भवति, सः भवति उत्थापना इति। तदनन्तरं परिवर्तनम्। यस्माच्च लोकपालानां परिवृत्य चतुर्दिशं वंदनानि प्रकुर्वन्ति तस्माच्च परिवर्तनम्। पूर्व आदि दिशाओं के अधिपति लोकपालों की चारों ओर घूमकर वंदना करना परिवर्तन कहलाता है। चतुर्षु दिक्षु वयं तु इदं स्वीकुर्मः यत् दश दिशासु मध्ये दश तस्य लोकपालाः भवन्ति। अर्थात इत्थं सर्वेषां देवानां यदा वंदना क्रियते भ्रमणं कृत्वा अर्थात प्रदक्षिणारूपेण तर्हि तत् परिवर्तनम्। अधुना आशीर्वचन संयुक्ता नित्यं यस्मात् प्रयुज्यते देवत् विधिनिपादीनां तस्मात् नांदी शक्यता। अर्थात नांदीतः पूर्वम् एते विषयाः भवन्ति। नांदी भवेत्
ततः पूर्वम एते सर्वे विषया भवन्ति तदनन्तरं नांदी स्थापनीया। अर्थात नांदीतः पूर्वम अर्थात नांद्या स्थापनात् पूर्वम अपि एते विषयाः योजनीयाः भवेयुः इति। तदा नांदिका आशीर्वचन संयुक्ता नित्यम यस्मात् प्रयुज्यते देवद्विज निपातीनां तस्मात् नांदी संज्ञाता। अत्र अस्ति आशीर्वचन संयुक्ता आशीर्वादात्मकं नित्यम यस्मात् प्रयुज्यते सर्वदैव यस्मात् प्रयुज्यते देवद्विज निपातीनां देवानां द्विजानां निपातीनां तत्र वंदना क्रियते तस्मात् नांदी संज्ञाता। अतएव सा नांदी कथ्यते। तत्र देवानां द्विजानां नृपादीनां च स्तुति क्रियते। इत्थम् एषा नान्दी। तर्हि नान्दी एषा। पुनः अग्रे अस्ति नान्दी पाठ्यविषये एव अस्ति। नान्दी पादानामन्तरेषु चित्रे पूर्वरङ्गे वर्धमानं प्रयोज्यं प्रागुक्तलक्षणम् अन्ये तु गीतप्रयोगादनन्तरं शुद्धे चित्रे पूर्वरङ्गे वर्धमानं प्रयोगम् इच्छन्ति। वस्तुतः एकः विषयः ज्ञातव्यः अस्ति यत् भारतेन नाट्यशास्त्रं यत् लिखितमस्ति तत्र सामान्यतः कारिकाः एव सन्ति अर्थात् श्लोकाः एव सन्ति, परन्तु मध्ये मध्ये तेन गद्यरूपेणापि केचन विषयाः स्थापिताः सन्ति। यथा रससूत्रमेव अस्ति विवाहानुभाव विचारी संयोगात् रसनिष्पत्ति, तत्र श्लोकबद्धता नास्ति, तत्र गद्यमेव अस्ति। तथैव अत्रापि किञ्चित् गद्यरूपेण दत्तमस्ति। तर्हि नांदी पाठ के अवसर पर उसके पादों के मध्य में चित्र पूर्व रंग हो तो वर्धमानक का प्रयोग करना चाहिए, जिसका लक्षण बतलाया जा चुका है। कुछ आचार्य गीतक के प्रयोग के पश्चात शुद्ध तथा चित्र पूर्व रंग में वर्धमानक का प्रयोग करने के पक्ष में है। एते विषयाः सन्ति विस्तरेण यदि वयं पश्यामः तर्हि चतुर्थेऽध्याये गीत विषये विस्तरेण बहु सूक्ष्मतया अनेकेषां विषयाणां विवेचनं तत्र कृतमस्ति। तदनन्तरं शुष्कावकृष्टा ध्रुवा तत्र भवेत्। तत्र शुष्काक्षरैरेव यवकृष्टा ध्रुवा यत तस्मात् शुष्कावकृष्टेयं जर्जर श्लोक दर्शिता। अब अवकृष्टा ध्रुवा का अर्थहीन ध्वनि में अक्षर मात्र के प्रतिध्वनन या कर्षण के द्वारा संयोजन किया जाता है, तो इसे शुष्कावकृष्टा ध्रुवा कहते हैं। ध्रुवा गीति यह जर्जर श्लोक के अवसर पर प्रस्तुत की जाती है अथवा इसका जर्जर श्लोक पाठ के अवसर पर प्रयोग किया जाता है। जर्जर विषय अभी विवेचनम पूर्वमस्ति। अहमपि उक्तवान् आसम् यत् वंशखण्ड यः तस्य अग्रिमः भागः जर्जरितः भवति, स एव जर्जरा भवति, तेन ध्वनि आगच्छति फट् फट् इति रूपेण। यथा वयं यत्र कुत्रापि देवालयेषु गच्छामः अथवा यथा अत्रैव पुरी मध्ये यदि वयं गच्छामः तदा ते ये पंडा जनाः भवन्ति ते अस्माकं शरीरेषु ताडनं कुर्वन्ति, तेन फट् फट् इति ध्वनिः आगच्छति। तथैव जर्जरेणापि इत्थं ध्वनिः आगच्छति। तर्हि जर्जरद्वारा अपि जर्जर श्लोकद्वारा अपि शुष्कावकृष्टा ध्रुवा भवेत् इति केवलं शास्त्र द्वारा इत्थम् उक्तमस्ति, अतएव तस्यैव विवेचनं करोमि, नाहं तस्मिन् विषये विस्तरेण जानामि। अस्तु, पुनः रङ्गद्वार यस्माद् अभिनय इत्थं विस्तरेण विवेचनम् अत्र आगतमस्ति। तर्हि अत्र पूर्वरङ्गविषये यत् उक्तमस्ति तत्र मत्पार्श्वे अभिनव भारती अपि अस्ति। तत्र अभिनव भारत्याम् एतेषां विषये किञ्चित् किञ्चित् स्थाने स्थाने अभिनव गुप्तः अपि लिखितवान् अस्ति। वस्तुतः पूर्वरङ्गः सः भवति यः
नाटकस्य आरम्भात् पूर्वं जायते। अस्तु, अधुना कोऽपि प्रश्नः तस्मिन् विषये अस्ति किम्? नास्ति। नहीं, मध्ये मधुलिका जी एव गतवती अस्ति। मधुलिका महोदया नास्ति महोदय। तथा एव नास्ति। भवतु नाम वयम् अग्रे भवामः। किन्तु बहु अस्पष्टता अभवत्। स्पष्टता तु अत्रैव अस्ति। नाट्यशास्त्रे एव तेन तत्र विवेचनम् अस्ति। नाट्यशास्त्रम् एव स्वीकृत्य मया तस्य विवेचनं कृतमस्ति। वस्तुतः नाट्यशास्त्रं तु न जानामि यद् भवत्सु कति जनाः नाट्यशास्त्रं दृष्टवन्तः सन्ति। अहं तु अत्र प्रदर्शितवान् अस्मि, परन्तु तत्र केन केन प्रकारेण विषयाः विवेचिताः सन्ति इति यदा भवन्तः द्रक्ष्यन्ति आश्चर्यं भविष्यति। केन प्रकारेण कस्यापि विषयस्य अतिसूक्ष्मतया तत्र विवेचनं जातमस्ति। मध्ये जनानां ह्रासः कथं जायते? अनेके अधुना केवलं 10 जनाः एव सन्ति। मध्ये 13-14 जनाः सन्ति। सापि आसीत्। भवतु, तर्हि अग्रे भवामः। आम् आम्। एतावत् जातमासीत् 27 श्लोकपर्यन्तं। तदनन्तरं 28 श्लोके आदौ विस्कम्भकं कुर्यात् अंकं वा कार्ययुक्तितः अपेक्षितं परित्यज्य नीरसं वस्तु विस्तरं यदा संदर्शयेत् शेषं कुर्यात् विस्कम्भकं तदा तदा तु सरसं वस्तु मूलादेव प्रवर्तते आदावेव तदांकः स्यात् आमुखाक्षेप संशय। वस्तुतः नाटकं अर्थात 10 रूपकेषु मध्ये नाटकं यत् भवति तन्नाटकं किं भवति अस्य विवेचनं जायमानमस्ति। तर्हि अग्रे उक्तमस्ति यत् आदौ विस्कम्भकं कुर्यात् अंकं वा कार्ययुक्तितः, अथवा अर्थात नाटकस्य आरंभे विस्कम्भकं कुर्यात् अथवा अंकं वा कार्ययुक्तितः। कार्ययुक्तितः कार्यदृष्ट्या यथा कार्यम् अस्ति, यथा नाटके कथा अस्ति, तर्हि नाटक कथा दृष्ट्या यदि आवश्यकता अस्ति तदा पूर्वमपि विस्कम्भकस्य स्थापना कर्तुं शक्यते अथवा साक्षात् अंकानां योजनं तत्र भवेत् इति। अर्थात् साक्षात् अंकानां योजनं भवितुम् अर्हति अथवा आवश्यकतायां सत्यां विस्कम्भकस्य प्रयोगः भविष्यति। तत्र पूर्वमुक्तम् आसीत् यत् विस्कम्भकः प्रवेशकश्च, द्वयोः मध्ये बहुभेदः नास्ति, परन्तु प्रवेशकः मध्यमपात्र अधमपात्रैः वा योज्यते, अतएव तत्र अधमपात्राणि सन्ति, अतएव तस्य प्रयोगः नाटकस्य आरंभे न भवेत्। अतएव नाटकस्य आरंभे यदि भवेदपि तर्हि विस्कम्भकस्य योजना करणीया। अन्यथा आवश्यकता नास्ति यत् विस्कम्भकस्य योजना भवेदेव। साक्षात् अंकानां स्थितिः आगच्छति। यथा अभिज्ञानशाकुन्तले वयं पश्यामः, तत्र विस्कम्भकस्य योजना प्रारम्भे नास्ति। अतएव कार्ययुक्तिदृष्ट्या
अर्थात यथा कथा अस्ति तद्दृष्ट्या साक्षात् अंकानां योजनम् अपि कर्तुं शक्यते। अस्तु, अपेक्षितं विस्कम्भकः कुत्र भवेत्? अस्य विवेचनमस्ति। अपेक्षितं परित्यज्य नीरसं वस्तुविस्तरं यदा सन्दर्शयेत् शेषं कुर्याद् विस्कम्भकं तदा। तर्हि विस्कम्भकं तदा कुर्यात्। कदा कुर्यात्? अपेक्षितं परित्यज्य नीरसं वस्तुविस्तरम्। अपेक्षितं अर्थात अपेक्षितं वस्तु, कथा वस्तु परित्यज्य नीरसं वस्तु विस्तरम्। नीरसं यत् वस्तु भवेत् तत्र नीरसं यद् वस्तु भवति तस्य यदि उल्लेखः करणीयः अस्ति तदा तत्र विस्कम्भकस्य योजना करणीया। अर्थात शुष्क रूपेण यदा कथा वस्तुना उल्लेखः करणीयः भवति यत् अधुना पर्यन्तम् इत्थम् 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 अभवत्, अनन्तरम् अग्रे इत्थं भविष्यति, तदा विस्कम्भकस्य योजना करणीया इति। यदा सन्दर्शयेत् शेषं, यदा शेषं सन्दर्शयेत् अर्थात अवशिष्ट भागानां येषां विषयाणां नाटकेषु प्रयोगः न भवति तादृशानां विषयाणां प्रयोगः, शिष्टानां विषयाणां प्रयोगः विस्कम्भकेषु करणीयः इति। अतएव विस्कम्भकस्य योजना नीरस वस्तूनां स्थापनार्थं कर्तुं शक्यते। यदा तु सरसं वस्तु मूलादेव प्रवर्तते आदावेव तदङ्कः स्यात् आमुखाक्षेप संश्रया। तर्हि किं भविष्यति? यदि इत्थं नास्ति, यदि सरसं वस्तु अस्ति तर्हि मूलादेव प्रवर्तते, मूलतः एव अर्थात प्रारंभतः एव यदि सः विषयः स्थापनीयः भवति तर्हि आदावेव तदङ्कः स्यात्। तर्हि आदौ एव अंकस्य स्थापना भवेत्। अंकानां स्थापना आदितः एव भवेत्, प्रारंभतः एव भवेत्। परन्तु यदि आरंभतः एव अंकानां योजना भविष्यति तदा किम् आवश्यकम् अस्ति? एतस्मिन् विषये बहु संक्षेपेण उक्तमस्ति। स्यात् आमुखाक्षेप संश्रय। आमुखेषु, आमुखं नाम विज्ञेयं नाम्ना प्रस्तावना अपि सा आमुखमेव प्रस्तावना। तर्हि प्रस्तावनायाम् अथवा आमुखे तस्य विषयस्य आक्षेपः भवेत्, तस्य विषयस्य किञ्चित् उल्लेखः भवेत्। अर्थात यदि विस्कम्भकस्य योजना न भविष्यति तदा केन प्रकारेण अधुना पर्यन्तं नाटके किं जातम् अथवा कथायां किं जातम् अस्ति, नाटके न कथायां किं जातम् अस्ति अस्य ज्ञानं कथं भविष्यति? एतदर्थम् उच्यते यत् प्रस्तावनायाम् अथवा आमुखे अस्य विषयस्य किञ्चित् निर्देशः स्यात्। यथा विज्ञानशाकुन्तले एष राजेव दुष्यन्तः सारङ्गेनातिरङ्गसा इति सूत्रधारः कथयति। तर्हि तेन वयं जानीमः यत् दुष्यन्तः अस्ति, सः जङ्गले आगत्य मृगस्य अनुसरणं कृत्वा मृगयां प्रदर्शयति। तर्हि एषः विषयः यः आगच्छति सः विषयः प्रस्तावनायामेव अथवा आमुखे एव
केवलं निर्देश मात्र रूपेण आगतम् अस्ति। तेन कथाया किंचित ज्ञानम् अस्माभिः क्रियते। अतएव तत्र विस्कम्भकस्य आवश्यकता नास्ति। अतएव यदा तु सरसं वस्तु मूलादेव प्रवर्तते, मूलतः एव प्रारंभतः एव यदा सरसं वस्तु प्रवर्तते तथा तदा आदौ एव तदा अंकः, तदा आदौ एव अंकस्य स्थापना भवेत्। अर्थात विस्कम्भकस्य आवश्यकता नास्ति, साक्षात् अंकस्य आरंभः भवेत्। तर्हि परन्तु तस्मिन् समये किं भवेत्? स्यात् आमुखाक्षेप संशयः। आमुखे विषयः आक्षिप्तः भवेत्, तस्य संश्रयं नीत्वा, तस्य आश्रयं नीत्वा अग्रे अंकः भवेत्। इत्थं तस्यैव अनुसरणं कृत्वा आश्रयं स्वीकृत्य अग्रे कथा वस्तुनः उल्लेखः अंके भवेत्। अतएव यदा नीरसं वस्तु भवति तस्य सूचना दातव्या अस्ति, तर्हि विस्कम्भकस्य योजना भवेत्। परन्तु यदि तादृशं किमपि नास्ति, सरसं वस्तु साक्षात् अस्ति मूलतः एव, तदा साक्षात् अंकानां प्रयोगः भवेत्। परन्तु तत्र आमुखे कः भवति? सूत्रधारः, नटी इत्यादयः भवन्ति, पारिपाठिका इत्यादयः, विदूषकः यत्र कुत्रापि भवति। तर्हि सूत्रधारादिभिः कथा वस्तुना किंचित सूत्र रूपेण विवेचनं भवेत्। तं सूत्र रूपेण विवेचनं यदस्ति तस्य आश्रयं स्वीकृत्य अग्रे कथा वर्तेत, तदा अंकः साक्षात् आगच्छति। अस्तु, अग्रे अस्ति प्रत्यक्ष नेत्रिचरितो बिंदु व्याप्ति पुरस्कृतः अंको नाना प्रकारार्थ संविधान रसाश्रयः। प्रत्यक्ष नेत्रिचरितो अंकेषु किं भवेत्? अंकानां व्यवस्था नाटकेषु भवति। यत्र कुत्रापि अंकेष्वपि दृश्यानां विभाजनम् भवति। यत्र कुत्रापि रूपकेषु अंकाः न भवन्ति, अर्थात् दृश्यमपि भवति। प्रथमं दृश्यं, द्वितीयं दृश्यं, तृतीयं दृश्यम्, इत्थं दृश्य व्यवस्था अपि यत्र कुत्रापि भवति। रूपकेष्वपि बहुषु स्थानेषु अंक व्यवस्था न भवति, तत्र दृश्य व्यवस्था भवति। रूपकेषु प्रायः सर्वत्र दृश्य व्यवस्था एव जायते, अंक व्यवस्था तत्र न भवति। तर्हि अंकेषु किं भवेत्? एतस्मिन् विषये अत्र उच्यते यत् प्रत्यक्ष नेत्रिचरितो, प्रत्यक्षतया नेत्रिचरितं नेतु नायकस्य, नायकः कः भवति? यः अधिकारी भवति, यः आधिकारिक कथायाः स्वामी भवति, यस्य कथा मुख्या कथा भवति, सः नेता भवति। तर्हि प्रत्यक्षतया नेत्रिचरितस्य विवेचनं तत्र भवेत्। बिंदु व्याप्ति पुरस्कृतः, बिंदु इति अस्माभिः ज्ञातमस्ति यत् अर्थप्रकृतिषु बीजं बिंदुः पताका प्रकरी कार्यं च, एतानि पंच अर्थप्रकृतयः भवन्ति। तत्र द्वितीया अर्थप्रकृति बिंदु भवति। तस्य विवेचनम् इत्थम् अस्ति यत् नाटकेषु बीज रूपेण वस्तु आगच्छति, सः बीजः एव अन्ते फलं
प्रदर्शयति। सः बीजः एव फलरूपेण अन्ते आगच्छति। एष एव सिद्धान्तः। नाटकेषु बीजरूपेण यत् वस्तु उक्तं भवति वप् धातोः क्त प्रत्यये कृते उक्तं, यथा वच् धातोः उक्तं भवति तथैव वप् धातोः उक्तं भी भवति। तर्हि बीजे यद् वस्तु उक्तं भवति तदेव वस्तु अन्ते फलरूपेण आगच्छति। यथा मम कार्यमस्ति मुद्राराक्षसे, तर्हि मुद्राराक्षसे अथवा अगृहीते राक्षसे किमुत्खातं दन्तवंशस्य। यदि राक्षसः चंद्रगुप्त पक्षे न आगच्छति तर्हि किमपि अस्माभिः न प्राप्तमस्ति। इत्थं बीजस्य तत्र स्थापना भवति। अन्ते च वयं पश्यामः यत् राक्षसः चंद्रगुप्तस्य साचिव्यं स्वीकरोति, मन्त्रित्वं स्वीकरोति। अतएव बीजे यद् वस्तु अस्ति तद् वस्तु एव अन्ते फलरूपेण आगच्छति। सर्वत्र नाटकेषु इत्थमेव बीजरूपेण यः विषयः आगच्छति सः अन्ते फलरूपेण आगच्छति। तर्हि बीजः अस्ति, परन्तु अग्रे अस्ति बिन्दुः कः भवति। बिन्दुः इत्यस्य विवेचनं शास्त्रेषु अस्ति। यत् यथा जलस्य भाण्डः अस्ति, तत्र यदि एकं तैलबिन्दुं वयं स्थापयामः, प्रतीयते यत् सम्पूर्णे भाण्डे तत् व्याप्तम् भवति। तथैव बिन्दुः कथा वस्तुनः व्याप्तिं करोति, बिन्दुरूपेण सः विस्तारयति। अतएव बिन्दु इत्यस्य स्थापना भवति। परन्तु यदि धनञ्जयस्य यथा वचनम् अस्ति तथैव वचनं बहूनां शास्त्रकाराणाम् अस्ति। ते उक्तवन्तः सन्ति यत् अर्थप्रकृत्यां बिन्दु अर्थप्रकृतिः भवेत्, यत्नः अवस्था भवेत्, तदा प्रतिमुख संधि भवति। तर्हि अंकेषु बिन्दु स्थापनं भवेत् तर्हि कथं भविष्यति। अतएव बिन्दु रूपेण सर्वेषु अंकेषु किंचित् इत्थं वस्तु भवेत् यस्य स्थापनं भवेत्, तेनैव कथा वस्तु अग्रे प्रसरेत् इति अत्र बिन्दु इत्यस्य अभिप्रायः अस्ति। अर्थात् केवलम् अर्थप्रकृति रूपेण बिन्दुः न, अपितु बिन्दु अर्थात् बिन्दु रूपेण कथा सर्वत्रापि भवति। तर्हि बिन्दु रूपेण यह कथा भवति सा कथा एव अग्रे प्रसरति इति। अतएव बिन्दु इत्यस्य अभिप्रायः अत्र किंचित् भिन्न रूपेण अस्ति। तर्हि प्रत्यक्ष नेत्रिचरितो बिन्दु व्याप्ति पुरस्कृतः अंकः नाना प्रकारार्थ संविधान शास्त्रयः। तर्हि अंके नाना प्रकारार्थ नाना विधा अर्थाः संविधानं रसस्य च आश्रयः भवति। अत्र त्रयः विषयाः विस्तरेण भवन्ति। अंकेषु त्रयः विषयाः विस्तरेण भवेयुः। ते के सन्ति? तत्र अस्ति अर्थः, पुनः संविधानं, पुनश्च रसः इति। वस्तुतः वस्तु, रसः, संविधानकम अर्थात कथा,
इत्थं त्रयाणाम् अर्थविषये यः विषयः अस्ति सः विषयः संविधानं रसः च इत्थं सर्वेपि विषयाः तत्र भवेयुः। इत्थं तत्र एते त्रयः विषयाः निश्चयेन भवेयुः। अस्य विवेचनं विस्तरेण अत्र दत्तमस्ति। अस्तु, अग्रे अस्ति, अस्यैव विस्तारः अस्ति अग्रे। अनुभाव विभावाभ्यां स्थायिना व्यभिचारिभिः गृहीतमुक्तैः कर्तव्यम् अंगिनः परिपोषणम्। अंकेषु अनुभाव विभावाभ्यां स्थायिना व्यभिचारिभिः एते सर्वे विषयाः सन्ति। एतेषां विवेचनं तु अग्रे चतुर्थे प्रकाशे रस विवेचन क्रमे भविष्यति, परन्तु किंचित संक्षेपेण अहं कथयिष्यामि। अस्तु, तर्हि एते सर्वे भावाः ये सन्ति तैः भावैः गृहीतं मुक्तैः च, गृहीतम् उक्तैः न, गृहीतम् अमुक्तैः च किंचित अंशं गृह्णीयात्, कश्चित् अंशं त्यजेत्। सर्वान् विषयान् सर्वत्रापि स्थापनीयाः न भवेयुः। यथा आवश्यकता अस्ति तथैव अनुभावानां विभावानां स्थायी भावानां व्यभिचारी भावानां तत्र उल्लेखः भवेत्। इत्थं केचन अंशाः गृहीताः भविष्यन्ति, केचन अंशाः मुक्ताः भविष्यन्ति, त्याज्याः भविष्यन्ति। इत्थं कर्तव्यम् अंगिनः परिपोषणः। अंगिनः अंगिभावस्य, अंगिभावः का अंगिरूपेण यः रसः भवति, अंगिरूपेण यः स्थायी भावः भवति, स्थायी भावः एव तु रसः जायते। विभावानुभाव व्यभिचारी भावात् व्यभिचारी संयोगात् रस निष्पत्ति। अत्र रस निष्पत्ति अर्थात स्थायी भावः एव रसतां प्राप्नोति। अतएव अंगिनः इत्यत्र अंगिकः यः अंगिरूपेण रसः अस्ति, स्थायी भावः यः अस्ति, स एव परिपोषणं प्राप्नोति। इत्थं नाटकेषु अंगिरसस्य परिपोषणं जायते। तत्र किं भवति, यत् विभावानुभाव व्यभिचारी भावाः ये सन्ति तेषां सर्वेषां के अंशाः ग्राह्याः, के अंशाः त्याज्याः, तेषां निर्धारणं कृत्वा नाटककाराः एतस्मिन् विषये विवेचनं करिष्यन्ति। यत् अयम् अंशः ग्राह्यः, अयम् अंशः त्याज्यः, परन्तु तत्र लक्ष्यं स्यात् यत् अंगिनः परिपोषणं भवेत्। अर्थात् अंगिरसस्य अंगिभावस्य अर्थात् अंगिभावः स्थायी भावः तस्य परिपोषणं कथं भवेत् इदं निश्चयेन ध्यातव्यं भवेत्। अतएव केचन अंशाः त्याज्याः भवन्ति, केचन च स्वीकरणीयाः भवन्ति। अत्र मया एकस्मिन् दिवसे उक्तमासीत् यत् विभावाः आलम्बन रूपेण उद्दीपन रूपेण द्विविधाः भवन्ति। अनुभावः भवति, पुनश्च व्यभिचारी भावाः भवन्ति, अस्थायी भावाः भवन्ति। यदि अष्ट रसानां स्वीकृतिं वयं दद्मः तदा अष्टस्थायी भावाः अथवा शान्तोऽपि नवमो रसः इति स्वीकृत्य यदि कथयामः तर्हि नवरसाः भवन्ति, तर्हि नवस्थायी भावाः भवन्ति। पुनश्च व्यभिचारी भावाः त्रयस्त्रिंशत् व्यभिचारी भावाः उक्ताः सन्ति। त्रयस्त्रिंशत् व्यभिचारी भावानाम् उल्लेखः अस्ति, परन्तु अत्रैव अहं वक्तुमिच्छामि इदं सम्भवतः प्रायः
भवन्तः न जानीयुः, प्रायः भवन्तः न जानीयुः यत् व्यभिचारी भावा केवलं त्रयस्त्रिंशत् न सन्ति, अपितु यदि अष्टरसानां वयं स्वीकृतिं प्राप्नुमः, अर्थात् चिन्तयतु वत् अष्ट एव रसाः सन्ति, तर्हि अष्टरसेषु मध्ये ये स्थायी भावाः भवन्ति तेऽपि व्यभिचारी भावाः। आवश्यकतायां सत्यां तेऽपि व्यभिचारी भावरूपेण, अर्थात् स्थायी भावाः अपि रति हासस्य शोकस्य क्रोधोत्साहो भयं तथा इत्यादि रूपेण ये स्थायी भावाः सन्ति तेऽपि व्यभिचारी भावाः भवन्ति। परन्तु यदा कस्यापि रसस्य अंगित्वम् अस्ति, यथा श्रृंगारस्य अंगित्वम् अस्ति, तर्हि रतिभावः तत्र स्थायी भावः अस्ति। अतएव रतिभावं परित्यज्य सप्त ये भावाः भविष्यन्ति ते सप्त स्थायी भावाः व्यभिचारी भावाः भविष्यन्ति। अतएव चत्वारिंशत् व्यभिचारी भावाः। चत्वारिंशत् कथम्? एकः तु स्थायी भावः भविष्यति, अतएव त्रयस्त्रिंशत् व्यभिचारी भावाः, तत्र परिवर्तनं न भविष्यति। परन्तु अष्ट स्थायी भावेषु यस्य रसस्य अंगित्वम् अस्ति तस्य स्थायी भावं परित्यज्य अन्येषां रसानां ये स्थायी भावाः सन्ति ते स्थायी भावाः अत्र व्यभिचारी रूपेण भविष्यन्ति। अतएव चत्वारिंशत् व्यभिचारी भावाः भविष्यन्ति इति ध्यातव्यमस्ति। अस्तु, समापयामः। यदि कोऽपि प्रश्नः स्यात्। महोदयः, नमः, अहं पप्पु अस्मि। भवद्भिरुक्तम् इदानीं यत् अष्टस्थायी भावेषु यस्य रसस्य अङ्गित्वम् अस्ति, यस्य रसः अङ्गिरूपेण अस्ति, तं परित्यज्य सप्तस्थायी भावानां योजनेन चत्वारिंशत् इति संख्या भविष्यति। किन्तु यदा अस्माभिः रससंख्या 9 इति मन्यते चेत् एक चत्वारिंशत् तर्हि एक चत्वारिंशत् भविष्यति। आम्, व्यभिचारी भावानां गणना एक चत्वारिंशत् भविष्यति। वस्तुतः धनञ्जयेन शान्तरसस्य नाटकेषु रसत्वं नैव स्वीकृतमस्ति, परन्तु अत्र तु भवतः गुरुः अत्र विराजमानः अस्ति, तस्य कार्यं शान्तरसोपरि अस्ति। सः तु विस्तरेण अस्य विवेचनं कृतवान् अस्ति के कथं शान्तरसे शान्तीकरणं कुर्वन्ति इति। तस्य शोधप्रबन्धः एव अस्ति, प्रकाशितः अपि अस्ति। अहमपि स्वीकरोमि यत् नाटकेषु शान्तरसः भवेत्। ममापि कार्यं दार्शनिकनाटकेषु अस्ति, तत्र मया प्रतिपादितम् अस्ति यत् नाटकेषु अपि शान्तरसः भवेत् इति। अस्तु, एषः विषयः बहु विस्तृतः अस्ति। तर्हि यदि वयं नवरसानां स्वीकृतिं प्राप्नुमः तदा एक चत्वारिंशत् स्थायी भावाः भविष्यन्ति। स्पष्टम्? आं महोदय। महोदयः, पुनः यथा हिन्दीभाषायां रसानां संख्या इतोपि वर्धिता अस्ति, तादृशी स्थितिः किम् आधुनिकसंस्कृतसाहित्ये कैश्चित् विद्वद्भिः स्वीकृता? पश्यतु, एकः बहु उत्कृष्टः विद्वान् जातः अस्ति, डॉक्टर वी राघवन महोदय। सः चेन्नई नगरे निवसति स्म। अहं तेषां पार्श्वे गतवान् आसम्
1979 मध्ये तेन मिलितः सः मम डिलीट शोधप्रबन्धस्य धारामेव परिवर्तितवान्। केवलं सायङ्काले सः वाटिकायाम् उपविष्टः आसीत्, तत्र गत्वा अहं मेलनं कृतवान्। मया सह मम गुरवः प्रोफेसर् अयोध्याप्रसाद सिंह महोदयः अपि आसन्। सः अद्भुतः विद्वान्। तेन एकः ग्रन्थः एव लिखितः अस्ति, द नम्बर् आफ् रसास्। कति रसाः भवन्ति एतस्मिन् विषये मत्पार्श्वे सः ग्रन्थः अस्ति, द नम्बर् आफ् रसास् इति। तत्र तु तेन बहवः रसाः विवेचिताः सन्ति। मयापि कदापि एकः निबन्धः लिखितः अस्ति, तत्र मया 28 रसानाम् उल्लेखः कृतः अस्ति। अत एव यथा आधुनिकाः कथयन्ति यत् इत्थं रसाः सन्ति, सः नूतनः विषयः नास्ति। अस्माकं शास्त्रकाराः अपि बहूनां विवेचनं कृतवान् अस्ति, परन्तु नवाधिकाः ये रसाः सन्ति ते वस्तुतः रसाः न सन्ति, ते वस्तुतः भावाः एव सन्ति। चैव विवेचनं प्रायः शास्त्रकारैः कृतम् अस्ति। वस्तुतः एषः अभिनवगुप्तः ये अस्ति, सः तु किञ्चित् भिन्नम् एव अपि विषयं स्थापयति। सः कथयति यत् रसानां संख्या भवितुं नार्हति। अरे रसः तु आनन्दस्य स्रोतः अस्ति, तर्हि तत्र भेदः कथं भविष्यति? अत एव सः कथयति यत् रसः तु केवलम् एकः भवति। सः कथयति यत् महारसः भवति एकः एव रसः। तस्यैव वयं भेदरूपेण शृङ्गारहास्यकरुणविद इत्यादि रूपेण भेदं कुर्मः, परन्तु भेदः स वास्तविकः नास्ति। यथा वयं पूर्व दिशा, पश्चिम दिशा, उत्तर दिशा इति कथयामः, एषः काल्पनिकः सापेक्षः अयम्। इतः पूर्व दिशा अत्र अस्ति, ततः पूर्व दिशा भिन्नतया भविष्यति। इतः पश्चिम दिशा अत्र अस्ति, ततः गत्वा भिन्नता भवितुमर्हति। अत्रैव दिक् कालयोः विवेचनं वैशेषिक दर्शने अस्ति। दिक् कालयोः खण्डः न भवति, तथैव रसस्य खण्डः न भवेत् इति अभिनवगुप्तपादाचार्याः कथयन्ति। सः कथयति यत् रसः अखण्डः अस्ति, अत एव महारसः अस्ति इति महारसस्य स्थापनां सः कृतवान् अस्ति। अत एव अष्ट एव रसाः अथवा नवरसाः एव स्वीकरणीयाः। आं महोदय। जी महोदय, नमो नमः रामाचल। तो तर्हि महोदय यत्र सर्वमानसिद्धान्तः किं वर्तते? नाटके नवरसः स्वीकरणीयं या अष्टरसः वयं सामान्यबुद्धौ? एतस्मिन् विषये तारकान्त शुक्ल महोदयः एव सम्यक् रूपेण कथयिष्यति, यतोहि तस्य ज्ञानमस्ति तस्मिन् विषये। अस्तु, तर्हि भवभूति अस्मिन् विषये बहवः विद्वांसः अपि किञ्चित् न उक्तवन्तः सन्ति। अहं किं वक्तुं शक्नोमि, परन्तु अहं तु नवरसम् एव स्वीकरोमि। अहमपि स्वीकरोमि यत् नवरसाः एव सन्ति ये नाटकेषु भवेत्। महोदय 18 उक्त्वा लिखितवान् अस्ति, इदानीं 19 एव स्वीकरोति। सत्यं श्रीमान् सत्यं। जी महोदय, अत्र विस्कम्भकस्य प्रयोगः कुत्र भवति? अत्र नाटकेषु अथा सर्गस्य अन्ते प्रारम्भे वा? कुत्रापि विस्कम्भकस्य स्थापना कुत्रापि भवितुमर्हति, नाटकस्य आरम्भे अपि भवितुमर्हति, परन्तु विस्कम्भकवत् प्रवेशकः अस्ति, प्रवेशकस्य
स्थापना प्रथम अंकतः पूर्वं न भवेत्। स्थापना नाटकात् प्रारम्भे अर्थात् प्रारम्भे द्वितीय अंकस्य द्वयोः मध्ये अपि भवति। इत्थमस्ति। पुनश्च शुद्ध विस्कम्भकः मिश्र विस्कम्भकः भवति तस्य तत्र शुद्ध विस्कम्भके किं भवति यत् केवलं तत्र मध्यम पात्राणि भवन्ति। पुनः मिश्र विस्कम्भके मध्यम पात्राणि अधम पात्राणि अपि भवन्ति, अतएव मिश्र विस्कम्भकं भवति। अप्रयोगः तादृशयो भवति। प्रयोगः तादृशयो भवति यथा विस्कम्भकस्य। ओके, तत्र भेदद्वयमस्ति, शुद्ध विस्कम्भकः मिश्र विस्कम्भकश्च। शुद्ध विस्कम्भके केवलं मध्यम पात्राणि भवन्ति, मिश्र विस्कम्भके मध्यम पात्राणि तु भवन्ति एव, तत्र अधम पात्राणि अपि भवितुम् अर्हन्ति तत्र, परन्तु मध्यम पात्राणि तु निश्चयेन भवेयुः, परन्तु तत्र एकं द्वे पात्राणि अपि समीचीनं भवतु। समापयामः। आं महोदय। महोदय एकः प्रश्नः अवशिष्टः मम। अत्र अङ्कः आगतमस्ति आदावेव तदा अङ्कः, परन्तु अत्र रूपकस्य भेदमपि वर्तते, एकः अङ्कः नवम भागः, तो तद् द्वयोर्मध्ये कः भेदः इति कथं अग्रे तत्र भविष्यति स्पष्टता। अङ्कस्य यदा तत्र उल्लेखः भविष्यति, वस्तुतः अत्र अङ्क इति खण्ड अध्याय रूपेण अङ्कस्य विभाजनमस्ति। तत्र अङ्कः अस्ति यः रूपकस्य एकः भेदः, तत्र विस्तरेण भविष्यति। भवतु। आं महोदय। शान्तिमन्त्रं कुर्मः। श्रीमन्तः सुबोध कुमार साहू महोदयाः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांति। नमो नमः महोदय। जी महोदय नमो नमः। नमो नमः महोदय। कदाचित् महोदय प्रणमामि सर। कदाचित् मधुलिका महोदय नेटवर्क समस्या आसीत्, कतिवारम् आगतवती महोदय, पुनः आगतवती। अहं दृष्टवान् कदाचित् कतिवारम् आगतवती। अस्तु, प्रणमामि आचार्य। जी प्रणमामि सर। प्रणमामि आचार्य जी।